ओम एकम द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्ट नव दश एकादश मानः अस्मिन् होमे कर्मणि मंत्र विपर्यास विभर्ष विभूत उत्तरं गत्वा नो मन्योसामेध्ये महाधनस्य दोधनमभयो समाकृतमद्मभ्यो दत्तां वरुणस्य मन्योः प्रियं दधान रुद्राय कालरुद्राय सर्वान्तरुद्राय वीररुद्राय एतो अस्मितमकृत्वा जविधस्य प्रदेदः मन्याग्ररुज्जहेलाहं स्वातनोर्बलदेयाय मे स्वाहा अयं ते अस्मिपमे हरवाल्पदेजेन सहुरे विश्वदायः स्वाहा वज्रन्नस्योर्नभोजापे स्वाहा प्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्गनावभूरि योमृतेधरणं मध्यो సుస్వాగతం గుట్టపైన విచ్చేసిన భక్తులకు స్వాగతం సుస్వాగతం